इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। हैदराबाद नगरे स्काई रूट इन्फिनिटी कैंपस इत्यस्य उद्घाटनावसरे भारतस्य अंतरिक्षक्षेत्रं वैश्विक निवेशकानां कृते आकर्षकं गम्यस्थानं भवन्नस्तीति प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तम्। अस्य वार्तायाः लेखनस्य कश्चित् कालं प्राक् राष्ट्रपतिः द्रौपदी मुर्मुः ओडिशा विधानसभां सम्बोधितवती। रक्षामन्त्री राजनाथ सिंहः इंडोनेशिया देशस्य प्रतिरक्षा मन्त्रिणा सह नवदेहल्यां तृतीय रक्षामन्त्र्योः संवादस्य आध्यक्षं कुर्वन् सामरिक सहभागित्वेन सह गहन रक्षा सहकारं च पुनः दृढीकृतवान्। भारतस्य अर्थव्यवस्था सुदृढा अस्ति। जीएसटी परिष्कारैः अमेरिकीय शुल्कस्य प्रभावः न्यूनीकृतोऽस्तीति IMF इत्यनेन उक्तम्। अपि च इंडोनेशिया देशस्य उत्तर सुमात्रा प्रदेशे जलप्लावनेन भूस्खलनेन च 34 जनाः मृताः। अथ वार्ताः विस्तरेण। भारतस्य अंतरिक्षक्षेत्रं वैश्विकनिवेशकानां कृते आकर्षकं लक्ष्यं भवन्नस्तीति प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तम्। अद्य दृश्यश्रव्यमाध्यमेन स्काई रूट्स इन्फिनिटी कैंपस इति संस्थायाः उद्घाटनावसरे भाषमाणः श्रीमोदी भारतसर्वकारेण अंतरिक्षक्षेत्रे अनेकानि ऐतिहासिकानि परिष्काराणि स्वीकृतानीति अधोरेखितवान्। सः अवदत् यत् सर्वकारेण अंतरिक्षक्षेत्रं नैजनवान्वेषणाय उद्घाटितमस्ति, येन देशस्य नवोद्योगिनः वैज्ञानिकाश्च पर्यावरणव्यवस्थया सह सुसम्बद्धतया कार्यं कर्तुं समर्थाः भवन्ति। आगामिषु वर्षेषु वैश्विक अंतरिक्ष अर्थव्यवस्था बहुगुणिता वर्धिता भविष्यति। देशस्य युवभ्यश्च अद्भुतानि नूतनानि अवसराणि उद्घाटयिष्यन्तीति प्रधानमन्त्रिणा मोदिना उल्लिखितम्। स्काई रूट का इन्फिनिटी कैंपस भारत की नई सोच, इनोवेशन और सबसे बड़ी बात यूथ पावर का प्रतिबिंब है। हमारी युवा शक्ति की इनोवेशन, रिस्क टेकिंग एबिलिटी और एंटरप्रेन्योरशिप आज नई बुलंदी छू रही है। आने वाले समय में भारत ग्लोबल सैटेलाइट लॉन्च इकोसिस्टम में एक लीडर बनकर उभरेगा। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य ओडिशा विधानसभायाः शीतकालीन सत्रस्य प्रथमे दिने सभां सम्बोधितवती। इतिहासे प्रथमवारं भारतस्य राष्ट्रपतिः ओडिशा विधानसभायां सम्बोधनं करोति। राष्ट्रपतिः मुर्मुः स्वीय गृहराज्यस्य द्विदिवसीय यात्रायां सम्प्रति अस्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य उक्तवती यत् भारतीय सशस्त्र सेनाः राष्ट्रस्य सार्वभौमत्वस्य रक्षणे कौशलयुततया देशभक्तेः निदर्शनम् अकुर्वन्निति। नवदेहल्याम् अस्य वर्षस्य चाणक्य डिफेन्स डायलॉग 2025 इति संवादकार्यक्रमं सम्बोधयन्ती राष्ट्रपतिः अवदत् यत् सशस्त्रसेनाः प्रत्येकस्मिन् सुरक्षाप्रतिसन्धौ उल्लेखनीयाम् अनुकूलतां संकल्पशक्तिं च प्रदर्शितवन्तः। सा अग्रे अवोचत् यत् ऑपरेशन सिन्दूर इत्यस्मिन् सद्यः एव प्राप्ता सफलता देशस्य आतंकवाद निरोधक कार्यनीतेः परिचायकः अस्ति। राष्ट्रपतिः अवधानं दत्तवती यत् विश्वं न केवलं भारतस्य सैन्यक्षमतायाः विषये अपितु शान्तेः नैतिक स्पष्टतायाः विषये अपि अवधानं ददातीति। Guided by our civilizational ethos of Vasudhaiva Kutumbakam, we have shown that strategic autonomy can coexist with global responsibility. Our diplomacy, our economy, and our armed forces together project an India that seeks peace but is prepared to protect its border and its citizens with strength and conviction. अवसरेऽस्मिन् सेनाध्यक्षः जनरल उपेन्द्र द्विवेदी अवदत् यत् संसारः बहुध्रुवीय व्यवस्थायां वर्धमानः अस्ति, यत्र प्रमुखाः शक्तयः निरन्तरं युध्यन्ते। दीर्घकालिका शान्तिश्च क्षीणा जायमानास्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair
कॉम इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। रक्षामन्त्री राजनाथ सिंहः तस्य इंडोनेशिया देशस्य प्रतिरक्षामन्त्रिणा जाफरने जामसोद्दीन इत्यनेन सह अद्य नवदेहल्यां भारत इंडोनेशिया देशयोः रक्षामन्त्र्योः तृतीय संवादस्य सह अध्यक्षतां कृतवान्। उभयनेतृभ्यां दीर्घकालिक सामरिक सहभागित्वमपि च उभयपक्षयोः मध्ये द्विपाक्षिक रक्षा सहकारः अपि दृढीकृतः। सभायाम् उभौ देशौ स्वतन्त्रं मुक्तं शान्तियुतं स्थिरं समृद्धं च इण्डो पेसिफिक प्रदेशं निर्वोढनाय महत्वं प्रति बलं दत्तवन्तौ। संयुक्त राज्य अमेरिकादेशे भारतस्य राजदूतः विनय मोहन क्वात्रा वाशिंग्टन नगरे अमेरिकादेशस्य उपसचिवं जैकब एस हेल्बर्ग इत्यनेन सह मिलित्वा परस्परं लाभप्रदं व्यापार व्यवहारं च तन्त्रज्ञानं सहकारं चर्चितवन्तौ। सामाजिक कार्यजालीय संदेशे श्री क्वात्रा अवदत् यत् व्यापार व्यवहारः सामरिक व्यापार संवादः प्रौद्योगिकी सहकार इत्यादिषु द्विपक्षीय आर्थिक विषयेषु विस्तृतः संवादः अभवदिति। अन्ताराष्ट्रिय मुद्राकोषेन IMF इत्यनेन भारतस्य अर्थव्यवस्था 25,200 तमवर्षे 6.6% पर्यन्तं वृद्धिं प्राप्स्यतीति उक्तम्। भारतस्य कृते वार्षिक मूल्यांकनं समाप्य तस्य कार्यकारी मण्डलस्य वक्तव्ये IMF इत्यनेन उल्लिखितं यत् वस्तुसेवाकरः तस्य परिष्कारश्च अमेरिकादेशेन आरोपितस्य 50% शुल्कस्य प्रतिकूलप्रभावात् देशं रक्षणाय साहाय्यं करोतीति। भारतीय अन्ताराष्ट्रिय चलच्चित्र महोत्सवः IFFI 2025 इत्यस्य 56तमे संस्करणे अद्य गोवा राज्यस्य मुख्यमन्त्री श्री प्रमोद सावन्तः सुप्रसिद्धस्य छायाचित्रग्राहकस्य चलच्चित्रनिर्मातुश्च के वैकुण्ठवर्यस्य सम्मानाय स्मारकमुद्राङ्कनं प्रकाशितवान्। के वैकुण्ठवर्येण 35 चलच्चित्रेषु विज्ञापनेषु वृत्तचित्रेषु च कार्यं कृतमस्ति। सर्वोच्च न्यायालयेन केन्द्राय दिव्यांगजनान् विरुध्य अपमानजनकं वक्तव्यं वारयितुं कठोर विधिं विचारयितुम् आदिष्टमस्ति। दिव्यांगानां गौरवस्य रक्षणार्थं कठोरस्य विधानस्य आवश्यकतायाः विषये अवधानं कृत्वा सर्वोच्च न्यायालयेन अद्य केन्द्रम् उद्दिश्य दिव्यांगानां तथा दुर्लभानाम् आनुवांशिक विकाराणाम् उपरि व्यङ्ग्यापमानजनकं भाषणं SC/ST अधिनियमानुरूपं दण्डात्मकम् अपराधं कर्तुं विधिनिर्माणस्य विषये विचारः करणीयः इति सूचितम्। केन्द्रीय प्रत्यक्षकर मण्डलेन CBDT इत्यनेन करदातृभ्यः अग्रिममासस्य 31 दिनाङ्के उत वा पूर्वमेव हि स्वेच्छया स्वस्य विवरणपत्राणां समीक्षां संशोधनं च कर्तुं दिङ्निर्देशाय एकं विशेषाभियानम् आरब्धमस्ति। लोकसभाध्यक्षः ओम बिर्लावर्यः अद्य नवदिल्ल्यां निम्नसदनस्य प्रथमाध्यक्षं गणेश वासुदेव मावलंकर तस्य जन्मदिवसस्य अवसरे पुष्पाञ्जलिम् अर्पितवान्। राज्यसभायाः उपसभापतिः हरिवंशः, लोकसभायाः महासचिवः उत्पलकुमार सिंहः, अन्ये च गणमान्यजनाः अस्मिन् अवसरे उपस्थिताः आसन्। श्री मावलंकरः 37+ऊनविंशतिशततमे वर्षे अहमदाबाद नगरात् बॉम्बे विधानसभायाः सदस्यत्वेन स्वस्य विधायि यात्राम् आरब्धवान्, अपि च 46+ऊनविंशतिशततमवर्षपर्यन्तं तस्य अध्यक्षः आसीत्। गृहमन्त्री अमितशाहः अद्य नवदिल्ल्यां बिहारस्य उपमुख्यमन्त्रिणा सम्राट चौधरी इत्यनेन सह मिलितवान्। सामाजिकान्तर्जालीय सन्देशे श्री शाहः अवदत् यत् बिहारस्य जनाः अत्यधिक बहुमतेन NDA सर्वकारस्य निर्माणं कृतवन्तः। सः अवदत् यत् NDA सर्वकारः विकसितस्य बिहारस्य कृते सुशासनं सुनिश्चेतुम् इतोपि अधिकशक्त्या कार्यं करिष्यतीति। इंडोनेशिया देशस्य उत्तर सुमात्रा प्रान्ते प्रचण्ड वृष्ट्या जलप्लावनेन च भूस्खलनेन च न्यूनातिन्यूनं 34 जनाः मृताः। उत्तर सुमात्रा प्रदेशस्य आरक्षाधिकारी फेरी वालिंगटुंग इत्यसः अवदत् यत् अधुनापि 52 जनाः लुप्ताः सन्तीति। इंडोनेशिया देशस्य ऋतुविभागानुसारम् इंडोनेशिया देशस्य सुमात्रा द्वीपे एकः दुर्लभः उष्णकटिबन्धीय चक्रवातः आगत्य प्रत्यावर्तितः इति वार्ताः।